Jai Sri Krishna. This video is for Geeta Olympiad 2025. My name is C. Ratnamachari, reciting the Adhyaya 17, Saptadashojjayaha, Siddhatraya Vibhaga Yogo Namaha. Om Sri Paramatmane Namaha. श्रीमद्भगवद्गीता अथ सप्तदशोऽध्यायः। अर्जुन उवाच यशास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वमाहो रजस्तमः। श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देहिनां सस्वभावचा सात्वकी राजसी चैव तामसी चेति तं शृणु। सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत। श्रद्धामयोऽयं पुरुषो यो यच्छद्रं स एव च। यजन्ते सात्विका देवान् यक्षरक्षांसि राजसा प्रेतान् भूतगणाश्चान्ये यजन्ते तामसा जनाः। अशास्त्रविहितं घोरं तप्यन्ते ये तपो जनाः दम्भोऽहङ्कारसंयुक्ताः कामरागबदान्विताः कर्षयन्तः शरीरस्थं भूतग्राममचेतसः मां चैवान्तशरीरस्थं तान् विद्यासुरनिश्चयान्। आहारस्वपि सर्वस्य त्रिविधो भवति प्रिय यज्ञस्तपस्तदा दानं तेषां भेदमिमं शृणु। जय आयुस्सत्त्वबलारोग्य सुखप्रीतिविवर्धनः रस्यास्निग्धाः स्थिराभुज्या आहाराः सात्विकप्रियाः कट्वं ललवणाच्युष्णा तीक्ष्णरूक्षविदायिनः आहारा राजसश्रेष्ठा दुःखशोकमयप्रदाः यातयामं गतरसं पूतिपर्युषितं च यत् उच्छिष्टमपि चामेद्यं भोजनं तामसप्रियम्। अफलाकाङ्क्षिभिर्यज्ञो विधिदृष्ट्यो भयुज्यते यष्टव्यमेवेति मनः समाधाय स सात्विकः। अभिसन्धाय तु फलं दम्भार्थमपि चैव यत् युज्यते भरतश्रेष्ठ तन्यज्ञं विद्धि राजसं। विधिहीनमसृष्टान्नं मन्त्रहीनमदक्षिणं श्रद्धाविरहितं यज्ञं तामसं परिचक्षते। देवद्विजगुरुप्राज्ञा पूजनं शौचमार्दवम् ब्रह्मचर्यमहिंसा च शारीरं तप उच्यते। अनुद्वेगकरौ वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायन्त्यभ्यसनं चैव प्राङ्मयं तप उच्यते। मनः प्रसादसौम्यत्वं मौनमात्मविनिग्रहः भावसंशुद्धिरीत्येतस्तपो मानसमुच्यते। श्रद्धया परया तप्तं तपस्तत्त्रिविधं नरैः अपलाकाङ्क्षिभिर्युक्तैः सात्विकं परिचक्षुते। सत्कारमानपूजार्थं तपोदम्भेन चैव यत् क्रियते तदिह प्रोक्तं राजसं चलमध्रुवम्। मूढग्राहेणात्मनो यत्
पीडया क्रियते तपः परिशोध्यनार्थं वा तद्धामसमुदाहृतं दातव्यमिति यद्दानं धीयतेनुपकारिणे देशे काले च पात्रेश्च तद्दानं सात्विकं स्मृतं यत्तु प्रत्युपकारार्थं फलमुद्दिश्य वा पुनं धीयतेषु परिक्लिष्टं तद्दानं राजसंस्मृतम् अदेशकाले यद्दानम् अपात्रेभ्यश्च दीयते असत्कृतमवज्ञातं तद्दामसमुदाहृतम् ॐ तत्सदिति निर्देशो ब्राह्मणास्त्रिविधं स्मृतं ब्राह्मणाश्चेन वेदैश्च यज्ञाश्च विहिताः पुराः तस्मादोमित्युपहृत्य यज्ञदानतपःक्रियाः प्रवर्तन्ते विधानोक्तः सततं ब्रह्मवादिनं तदिच्छनभिसन्धाय फलं यज्ञतपःक्रियाः दानक्रियाश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सदिच्छेतत्प्रयुज्यते प्रशस्तः कर्मणि तथा सच्छब्दं प्रार्थयुज्यते यज्ञे तपसि दाने च स्थितिः सद्धिति चोच्यते कर्म चैव तदर्थीयं सदिच्छेवाभिधीयते अश्रद्धया हुतं दत्तं तपस्तप्तं कृतं चेत् असदित्युच्यते प्रार्थ न च तत्प्रेत्य नो इह ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रद्धत्रयविभागयोगो नाम सप्तदशोऽध्यायः। ॐ श्रीकृष्णार्पणमस्तु।